माता की। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तां महावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं इन्द्रेयं कामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्याम् अस्तिनाथः प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी कुशलां। तां स्वस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं कृत्वां तद्वयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वामृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च वाक्या लक्ष्मीः। उपैतु मां देवसखीर्तिश्च मणिना सह साधुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे। शुद्धिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वाण्यर्वदमे गृहात्। गन्धद्वारान्तुलाधर्षां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं। मनसः काममाभूतिं वाचः सत्यमशीमहि। पशूनागं रूपमह्नस्य मयि श्रीश्रयतां विशः। कर्दमेन प्रजा भूता मे सम्भवकर्दमा। श्रियं मासे मे कुले मातरं पद्ममालिनीम्। आपश्रयन्तु स्निग्धान् चिक्लीतवस मे गृहे च देवीं मातरगं श्रियं मासे मे कुले। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तां मावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् इन्देयं पुरुषाहम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षीं विष्णुप्रिये विष्णुमनोनुकूले तत्पादपद्मं महि सन्निधस्व।